अधुना जॉन् ग्लेन् कोलम्बस् एर्पोर्ट् मध्ये अस्मि अहम् इदानीम् अहं दर्शितवान् अस्माकं कार्यालयस्य विज्ञापनम् अत्र जॉन् ग्लेन् कोलम्बस् CMH एर्पोर्ट् मध्ये इदानीम् अहं दृष्टवान्। तद् दृष्ट्वा महान् आनन्दः जातः। अतः अहम् एतस्य चित्रस्य चित्रीकरणं कुर्वन् अस्मि। इदानीं तु अत्र प्रातः पादोन 8:00 अद्य 2026 वर्षस्य जनवरी मासस्य 23 दिनाङ्कः शुक्रवासरः। इतः अहं डाल्लस् इति स्थानं प्रति गच्छन् अस्मि प्रातः काले एव। विमानयानं सायङ्काले आसीत्, किन्तु अत्र तु हिमवृष्टिः भवति श्वः प्रातः आरभ्य। किन्तु डल्लास् मध्ये अद्य सायङ्काल हिमवृष्टिः भवति, अतिहिमवृष्टिः इत्युक्ते 12 इञ्च् हिम अत्र मार्गे सर्वत्र भवति इति अत्र कालावस्था सूचना अस्ति। अतः यावत् शीघ्रम् इतः गच्छामि तावत् सम्यक् इति मम सहकार्यकर्तारः अमेरिका मध्ये ये कोलम्बस् मध्ये कार्यालये कार्यं कुर्वन्तः सन्ति ते उक्तवन्तः। अतः अहं पूर्वमेव अद्य मम विमानयानस्य आरक्षणं सायङ्कालस्य कृते आसीत् पूर्वं। तद् इदानीम् अहं सायङ्कालस्य विमानयानस्य आरक्षणं तद् पूर्वं कृत्वा इदानीं प्रातःकालस्य नयाने इदानीं गन्तुम् इदानीं प्रतीक्षां कुर्वन् अस्मि। अतः एव मध्ये अहं दृष्टवान् अस्माकं कार्यालयस्य वर्टिव् इति व्यवसायस्य अत्र विज्ञापनं दृष्टवान्। अतः एव अहम् अत्र किञ्चित् समयं स्वीकृत्य एतत् सर्वम् इदानीं दर्शयन् अस्मि। धन्यवादः। तादः कोलम्बस् इति स्थानम् अमेरिकातः ओहयो इति राज्ये अस्ति कोलम्बस् इति स्थानं। ततः इदानीं वदन् अस्मि। धन्यवादः।